है उपसर्गा धृति धातु। दिस कॉल इज नाउ बीइंग रिकॉर्डेड। उपसर्गा धृति धातु यह बहुत ही विलक्षण सूत्र है। विलक्षण सूत्र इसलिए है कि इस सूत्र में तदाद विधि भी होती है और तदंत विधि भी होती है। आपने अभी तक ऐसे सूत्र देखे होंगे जहां या तो तदाद विधि होती है तो तदंत विधि नहीं होती, और जहां तदंत विधि होती है तो तदाद विधि नहीं होती। पर यह सूत्र ऐसा है कि यहाँ तदाद विधि भी होगी और तदंत विधि भी होगी, इसलिए यह विलक्षण सूत्र है। यह हमारा आपका चिंतन करने का तरीका है, इस सूत्र को हम किस तरह से समझते हैं। तो उपसर्गात इति पंचम एक वचनांतम, रीति इति सप्तम एक वचनांतम, धातु इति सप्तम एक वचनांतम। आहत्य सूत्रेस्मिन त्रीणि पदानि सन्ति, उपसर्गात रीति धातु। अत्र सूत्रेस्मिन आद्गुणः इति सूत्रात् आत् इति पञ्चम्यन्तं पदम् अनुवर्तते। एकः पूर्वपरयोः इति सूत्रस्य अधिकारः वर्तते एव, अतः आत् उपसर्गात्। उपसर्ग पदम ही विशेष्यम् आत् इति विशेषणम् येन विधिस्तदन्तस्य इत्यनेन अत्र तदन्त विधि अवर्णान्तात् उपसर्गात् इति अर्थः अत्र अनेन प्रकारेण भवति। तदन्त विधिना अदन्तात् उपसर्गात् अर्थात् अवर्णान्तात् उपसर्गात् इत्येवं रीत्या अत्र येन विधिस्तदन्तस्य इत्यनेन सूत्रेण तदन्त विधि क्रियते। अनन्तरं च रीति धातौ इत्यत्र यस्मिन् विधिस्तदादावलग्रहणे, अतः अत्र तदादिविधौ सत्यां तदादिविधि यदा क्रियते तदा ऋकारादौ धातौ इत्येवं रीत्या, अतः तदादि विधि अपि अत्र सूत्रेस्मिन् संजाता, अथ च तदंत विधि अपि अस्मिन् सूत्रे संजाता। आहत्य अस्य सूत्रस्य अर्थः निस्सरति अवर्णान्ताद् उपसर्गात् ऋकारादौ धातौ परे पूर्वपरयोः एकः वृद्धिरूपः आदेशः स्यात्। वृद्धि एकादेशः स्यात्, अतः सूत्र में तद अतीव विलक्षणम् यत्र तदादि विधि अपि तदंत विधि अपि एकस्मिन्नेव सूत्रे दृश्यते। अस्तु अस्य उदाहरणानि पश्यामः। उपग्रे ऋच्छति अत्र आद्गुणः इति सूत्रेण गुणः प्राप्नोति। गुणस्य अयम् अपवादः, अतः तं गुणं प्रवाद्य अनेन सूत्रेण अत्र अवर्णान्तात् उपसर्गात् ऋकारादौ धातौ परे सति पूर्वपरयोः स्थाने वृद्धिरेकादेशः क्रियते। अत्र वृद्धिश्च आ इति ऋकार यो ही आदेशः भवता वर्तते एव, अतः आर इति वृद्धिर्भविष्यति। यतो हि ऋकारस्य स्थानं मूर्धा, अतः अत्र रपरत्वं कृते सति आर इति रेफस्यापि स्थानं मूर्धा वर्तते, अतः समानस्थायिनः स्थाने समानस्थानिकं समानस्थानवत् आदेशः आर इति वृद्धिः अत्र क्रियते, अतः अत्र
स्थिर जाता उपार क्षति, उपार क्षति, अत्र उपार क्षति उप आर क्षति इत्यस्याम अवस्थायाम रेफस्य पदान्तत्वं प्रसाध्यते, तेन रेफस्य पदान्तत्वं कथं प्रसाध्यते, तत्प्रसादकं सूत्रं वर्तते अन्तादिवच्च, अग्रिमं सूत्रं वर्तते उपार्च्छति प्रार्च्छति उभयत्र रेफस्य पदान्तत्वं प्रसाद्य, अत्र रेफस्य विसर्गः कथं विसर्गस्य आपत्तिः अत्र करिष्यते, खर्वसाने विसर्जनीय इत्यनेन सूत्रेण रेफस्य स्थाने विसर्गः करिष्यते, तदर्थं पूर्वं अत्र रेफस्य पदान्तत्वम् आवश्यकं वर्तते, अतः तं साधयितुं पदान्तत्वं साधयितुं अत्र सूत्रं वर्तते अन्तादिवच्चेति सूत्रम्। अन्तादिवच्चेति सूत्रं वयम् इदानीं पश्यामः। अन्तादिवत् अथ च इति पदद्वयम् अत्र वर्तते, अस्मिन् सूत्रेपि एकः पूर्वपरयोः इति सूत्रम् अधिक्रियते। एकः पूर्वपरयोः इत्यत्र पूर्वस्य परस्य च, पूर्वस्य परस्य च, पूर्वश्च परश्च इति पूर्वपरौ तयोः पूर्वपरयोः, तो तत्र पूर्वपरयोः इत्यस्य को अभिप्रायः, पूर्वस्य परस्य च इत्येवं पूर्वस्य परस्य उभयोः स्थाने एकादेशः भवति, अतः पूर्वस्य इत्यस्य अन्वयः यथासङ्ख्यमङ्गेशः समानामिति सूत्रसहकारेण अन्त शब्देन सह अन्वयः भवति, पर इत्यस्य परस्य इत्यस्य अन्वयः आदि इति शब्देन क्रमात् अन्तादिवत्, अत्र शब्दः वर्तते आदिशब्दश्च वर्तते, अन्तादिभ्यां तुल्यम् अन्तादिवत्, अत्र इत्येवं रीत्या वत् प्रत्ययः तो अत्र क्रमात् ध्यानं देयं यथासङ्ख्यमनुदेशः समानाम् इत्यनेन सूत्रेण अत्र अन्त आदि इति अन्तः वर्तते, आदि वर्तते, पूर्वम् अन्तः इति शब्दः अनन्तरम् आदिशब्दः, एवमेव एकः पूर्वपरयोः इत्यत्र पूर्वपरयोः इत्यत्र पूर्वशब्दः पूर्वं वर्तते, परशब्दः तदनन्तरं वर्तते, अतः आदिमः यः शब्दः तस्य अन्वयः अन्त इति शब्देन सह वत् प्रत्ययस्य अन्वयः तत्र पूर्वः अन्तवत् इत्येवम् आदिवत् इत्येवं रीत्या अन्वयः कर्तव्यः, अतः अस्य सूत्रस्य अर्थः भवति योऽयम् एकादेशः, ये जो एकादेश चाहे वृद्धि हो चाहे गुण हो, योऽयम् एकादेशः सः एकादेशः एकः, एकः पूर्वपरयोः सूत्रस्य अधिकारः वर्तते खलु, अतः एकः आदेशः, एकः आदेशः कीदृशः, पूर्वपरयोः स्थाने पूर्वपरयोः स्थाने भवन् यः एकः आदेशः, सः आदेशः पूर्वस्य अन्तवत् भवति, परस्य आदिवत् भवति इत्येवं रीत्या पूर्वस्यान्तवत् परस्यादिवत् इत्येवं रीत्या अत्र अस्य सूत्रस्य अर्थः निस्सरति। अतीवसरलं वर्तते अस्य सूत्रस्य अभिप्रायविशेषः,
केवलं ध्यानेन अत्र पठितव्यं, ये पूर्वांत्मद् भावः कः भवति, परादिवद् भावः कः भवति। अत्र अनेन सूत्रेण स्थानिवदादेशो निर्विधौ सूत्रस्य आवश्यकता एव नास्ति इति, यद्यपि अतिदेश विशेषः अतिदेश विशेषं कर्तुं स्थानिवदादेशो निर्विधौ सूत्रं वर्तते, तेनापि अतिदेशः कर्तुं शक्यते, परन्तु सूत्रमेतत् न केवलम् अतिदेशं शास्ति, अपि तु पूर्वस्य एकादेशस्य अन्तोद्भावं करोति, परस्य एकादेशस्य आदिवद्भावं करोति। अतः अस्य पूर्वान्तवद्भावेन यत् अपराधिवद्भावेन अत्र यत् शास्त्रं प्राप्नोति, विसर्गादिकं कर्तुं रेफस्य स्थाने विसर्गादिकं कर्तुं, तदर्थम् अत्र पूर्वान्तोद्भावः क्रियते, प्रातिवद्भावः क्रियते। एतत् सर्वं प्रातिवद्भावस्य उदाहरणम् अग्रे आगमिष्यति, अत्र उदाहरणं वर्तते। अनया रीत्या एतद् वस्तुतः अतिदेशसूत्रं वर्तते, अतः पूर्वान्तोद्भावेन योऽयम् एकादेशः आर् रूप एकादेशः वृद्धिरूप एकादेशः अत्र कृतः, उप अग्रे ऋच्छति, प्र अग्रे ऋच्छति, उभयत्र अत्र आर् इति एकादेशे कृते सति, उपार् छति, प्रार् छति इत्यत्र रेफे पदान्तत्वम् आनीयते, पदस्य सूत्रस्य अधिकारः वर्तते। अतः तदन्तविधिना अत्र पदान्तत्वं पूर्वस्य पदान्तत्वम् आनीयते। अस्तु, उपार् छति इत्यत्र रेफस्य पदान्तोद्भावात्, प्रार्च्छति इत्यत्रापि रेफस्य पदान्तोद्भावात् अनेन सूत्रेण माध्यमेन अग्रिमं सूत्रं प्रवर्तते। एतत् इति रेफस्य पदान्तत्वे इति मूले लिखितं वर्तते, अग्रिमं सूत्रं वर्तते खर्वसानयोर्विसर्जनीयः, खरि अवसाने च परे रेफस्य विसर्जनीयः स्यात् पदान्ते। अस्य सूत्रस्य अर्थः अपि सम्यक् रूपेण ज्ञातव्यः। खरवसानयोः, खर्च अवसानं च, यदि खरवसाने तयोः खरवसानयोः परयोः विसर्जनीयः, अर्थात् कस्य विसर्जनीयः? तो रेफस्य विसर्जनीयः। रेफस्य अनुवृत्ति कुतः आगच्छति? रोरीकं सूत्रं वर्तते, रोः इति पदं ततः षष्ठ्यन्तम् अनुवर्तते, पदस्य च अधिकारः अत्र भवति, अथ च पदस्य इत्यनेन सह तत्र विशेषणं रोः इति षष्ठ्यन्तं पदं भवति, अतः विशेषणे तदन्तविधिं कृत्वा रान्तस्य पदस्य इत्येवम् अर्थः, न तु पदान्तस्य रस्य, यतोहि विशेषणे तदन्तविधिर्भवति, विशेषणं पदं वर्तते रोः इति, रोरिति सूत्रात् रो इति षष्ठ्यन्तं पदम् अनुवर्तते, विशेषणं पदं वर्तते। कस्य विशेषणं? तर्हि पदस्य इति सूत्रस्य षष्ठ्यन्तस्य विशेष्यस्य विशेषणं वर्तते रोहिति, अतः विशेषणे तन्तविधिं सा प्रशास्य रान्तस्य पदस्य विसर्गः, न तु पदान्तस्य रेफस्य विसर्गः। कः अर्थः भविष्यति? रान्तस्य पदस्य विसर्गः, अथ च षष्ठी विभक्तिमाश्रित्य अलोन्त्यस्य इति सूत्रेण षष्ठीनिर्दिष्टस्य अलः अन्त्यस्य आदेशः भवति इति, रान्तस्य पदस्य यः अन्तिमः वर्णः रकारः वर्तते तस्य स्थाने रेफादेशः। कदा? खर्वसानयोः, खरिपरे
अवसाने च सत्याम सती, अवसाने च सती खरी च खरीवा परे इत्येवं रीत्या तत्र तदंताद विधिं विधाय अत्र अर्था अत्र स्फोरणीयः। खरी अवसाने च परे विसर्गान्तस्य पदस्य रेफा स्यात्, रेफान्तस्य पदस्य स्थाने रेफादेशः भवति खरिपरे अवसाने च, न तु पदान्ते रेफस्य विसर्जनीयः। पदान्ते इत्यत्र यः तन्तुविधिः कृतः तन्न समीचीनः। वस्तुतः अत्र दीक्षित महोदयैस्तु अत्र फलितार्थरूपेण एषा वृत्तिः लिखिता, अर्थस्तु स एव यत् रान्तस्य पदस्य विसर्जनीयः स्यात् खरिपरे अवसाने च इत्येवं रीत्या अत्र अर्थबोद्धव्यः। अयं च अर्थः खरि अवसाने रेफस्य फलितार्थः वर्तते, खरि अवसाने च परे रेफस्य विसर्जनीयः स्यात् पदान्ते। पदान्तस्य रेफस्य विसर्गः भवति अलोन्त्यस्य इति परिभाषया, पदान्तस्य यः अन्तिमः अल् वर्तते तस्य रेफस्य स्थाने विसर्गः स्वतः एव भविष्यति। अतः अस्य सूत्रस्य अर्थः सम्यक् रूपेण ज्ञातव्यः इति विसर्गे प्राप्ते। उपार्च्छति इत्यत्र तत्र पदान्तत्वं तु अस्ति पूर्वान्तोद्भावेन, उपार इत्यत्र रेफस्य पदान्तत्वम् आगतम्, प्रार्च्छति इत्यत्रापि रेफत्वम् आगतं पदान्तत्वम् आगतं। पदान्तस्य रेफान्तस्य पदान्तस्य रान्तस्य पदान्तस्य पदस्य रान्तस्य पदस्य रान्तं पदम् उपार इति प्रार इति, अतः रान्तस्य पदस्य विसर्गः स्यात् अलोन्त्यस्य सूत्रेण सहकारेण। अत्र अन्तिमः यः अल् रेफः र इति तस्य स्थाने विसर्गः आदेशः खर् खर्परकत्वात्, अत्र खर् परे वर्तते क्षति इत्यत्र छकारः खर् प्रत्याहारे समायाति, अतः खर्परकत्वात् अत्र विसर्गः प्राप्नोति इति विसर्गे प्राप्ते। अन्तोद्भावेन पदान्तरेफस्य न विसर्गः। तो कहा कि इस तरह से आप पूर्वांतोद्भाव से करके यदि आप पदांत रेफ को विसर्ग करना चाहो तो विसर्ग नहीं कर सकते। यद्यपि यहाँ पर विसर्ग प्राप्त है पूर्वांतोद्भाव के द्वारा, परंतु दीक्षित जी पंक्ति लिखते हैं कि अंतोद्भावेन पदांत रेफस्य न विसर्गः। अंतोद्भाव करके पदांत रेफ को आप विसर्ग करना चाहें तो विसर्ग नहीं कर सकते। क्यों? क्योंकि पाणिनि के सूत्र हैं ऐसे कई, उभयथर्क्षु इत्यत्र स्वयं पाणिनिना सूत्रे विसर्गः न कृतः। कर्तरिचर्षि देवतयोः इत्यत्र च अग्रे ऋषि चर्षि, अत्र स्वयं पाणिनिना सूत्रे रेफस्य विसर्ग स्थाने अन्तोद्भावेन विसर्गः न कृतः। अतः अन्येपि निर्देशाः वर्तन्ते तत्र तत्र सर्वत्र अन्तोद्भावेन पूर्वान्तोद्भावेन पदान्तत्वम् आदाय अत्र पदान्तस्य रेफस्य स्थाने विसर्गादेशः स्वयं स्वयमेव भगवता पाणिनिना स्वसूत्रेषु न कृतः। तर्हि प्रार्च्छति उपार्च्छति इत्यत्र रेफस्य स्थाने विसर्गः कथं भविष्यति? अतः पूर्वान्तोद्भावस्य सत्त्वेपि पदान्तत्व साधितेपि अत्र रेफस्य स्थाने विसर्गो न भविष्यति। अतः तत्र ज्ञापकं सूत्रं ज्ञापकाः निर्देशाः इव वर्तन्ते, उभयथर्चु कर्तर्चस्य देवतयोः इति सूत्रयोः निर्देशानुसारम् अत्र
रेफस्य खत्वम रेफस्य विसर्गत्वम न भवति। अस्तु प्रार्थत उपार्थति प्रयोगो सिद्धिस्तु जाता। इदानीं उपसर्गादि धातु सूत्रस्य विषये एव चर्चा क्रियते। यद् उपसर्गादि पदे सति धातु इति पदं किमर्थम्? यतो हि उपसर्ग संज्ञा धातुयोगे एव भवति। उपसर्ग संज्ञा विधायकम् इति सूत्रं वर्तते। क्रियायोगे प्रादीनां उपसर्ग संज्ञा क्रियते। उपसर्गाः क्रियायोगे तर्हि उपसर्गपदादेव उपसर्ग संज्ञया एव क्रियायोगत्वं धातुत्वं वा स्वयमेव आगमिष्यति। तदर्थं पुनः धातुग्रहणं किमर्थम् इति मनसि कश्चित् प्रश्नः समायाति। तदर्थं लिखति पे प्राग धातुपदे धातु कृते इत्तु भी शरणीय पे प्राग धातु इत्तु भी शरणीय सत्यं सत्यं ते तत्र उपसर्गेणैव धातोराक्षेपे सिद्धे। उपसर्गादृते धातु इत्यत्र धातुपदस्य धातु इति पदस्य धातु इति पदस्य का आवश्यकता? यतो हि उपसर्गत्वं धातुं विना नायाति। अतः उपसर्ग पद ग्रहणादेव धातोराक्षेपः सिद्ध्यति। अतः सूत्रेस्मिन् किमर्थं धातुपदं स्वीक्रियते इति एव जिज्ञास्यते। स्वयं ग्रंथकारेण लिख्यते यत् उपसर्गेण धातोराक्षेपे सिद्धे। धातु इति किमर्थं? तर्हि धातु इति इत्यस्य ग्रहणं वर्तते योग विभागेन पुनर्वृद्धि विधानार्थम्। धातु इति पदम् उपसर्गादृते धातु इत्यत्र धातु इति पदं वर्तते योग विभागेन पुनर्वृद्धि विधानार्थम्। योग विभागः अत्र कृत्वा उपसर्गादि इति एकं सूत्रं धातु इति एकं सूत्रम् इति योग विभागं विधाय पुनः वृद्धि विधानार्थम् अत्र धातुग्रहणं क्रियते। तेन ऋत्तिकः इति पाक्षिकोऽपि प्रकृतिभावोत्र न भवति। अत्र ऋत्तिकः इत्यनेन सूत्रेण यः प्रकृतिभावः क्रियते तस्य निषेधः अत्र अनेन योग विभागद्वारा कृतेन सूत्रेण धातु इति सूत्रेण तस्य निषेधः प्रकृतिभावस्य निषेधः अत्र क्रियते। अद्य महान् विलम्बः जातः। अतः समयः इदानीं परिसमाप्यते। अतः एषा पङ्क्तिः विचारिष्यते। अस्याः विचारः तत्रैव श्वः करिष्यते। अथ च ये खलु वर्तन्ते अस्माकम् आयोजकाः तेभ्यः अपि मया निवेदनं कृतं वर्तते यद् पञ्चक्षणात् प्रागेव नववादनात् पञ्चक्षणात् प्रागेव एषा कक्षा आरम्भणीया। तदर्थं संयोजनस्य कार्यं नववादनात् पञ्चक्षणात् प्रागेव सर्वं करणीयं येन विलम्बो न भवेत्। कदाचित् एवमेव अद्यापि कृतमासीत् एतैः आयोजकैः किन्तु नेटवर्क व्यवस्था का एवमेव व्यवहितं भवति। अतः पूर्वस्मादेव प्रयासः क्रियते चेत् तदा कदाचित् एषा व्यवस्था सुदृढा भवितुम् अर्हति। अतः अद्य नाधिकम् उच्यते। अत्रैव कक्षा एषा परिसमाप्यते। प्रश्नानां कृतेपि नास्ति अवसरः, समयः एव नास्ति। अतः स्वस्तनात् पुनः नववादनात् पञ्चक्षणात् प्रागेव आगत्य वयं मिलिष्यामः। पुनः कक्षा प्रचलिष्यति। अस्तु तावत्पर्यन्तं सर्वेभ्यो नमो नमः। स्वागतम्। प्रणमामि गुरुजी। स्वस्ति, मंगलं भूयात्।